अन्धकारनिवहं विनिहन्तु मीडे मूकात्मनामपि महाकवितावदान्यान् श्रीकाञ्चिदेशशिशिरीकृति जागरूकान् एकाम्रनाथ तरुणी करुणावलोकान् मातर्जयन्ति ममताग्रहमोक्षणानि माहेन्द्रनीलरुचिशिक्षणदक्षिणानि कामाक्षि कल्पितजगत्त्रयरक्षणानि त्वद्वीक्षणानि वरदानविचक्षणानि आनङ्गतन्त्रविधिदर्शितकौशलानाम् आनन्दमन्दपरिपूर्णितमन्थराणाम् तारल्यमम्ब तव ताडितकर्णसीम्नाम् कामाक्षि खेलति कटाक्षनिरीक्षणानाम् कल्लोलितेन करुणारसवेलितेन कल्माषितेन कमनीयमृदुस्मितेन मामञ्चितेन तव किञ्चन कुञ्चितेन कामाक्षितेन शिशिरीकुरुवीक्षितेन साहाय्यकं गतवती मुहुरर्जुनस्य मन्दस्मितस्य परितोषितभीमचेताः कामाक्षि पाण्डव च मूरिव तावकीना कर्णान्तिकं चलति हन्त कटाक्षलक्ष्मीः अस्तं क्षणान्नयतु मे परितापसूर्यम् आनन्दचन्द्रमसमानयतां प्रकाशम् कालान्धकारसुषमां कलयन् दिगन्ते कामाक्षि कोमलकटाक्षनिशागमस्ते ताटङ्कमौक्तिकरुचाङ्कुरदन्तकान्तिः कारुण्यहस्तिपशिखामणिनाधिरूढः उन्मूलयत्व शुभपादपमस्मदीयम् कामाक्षि तावककटाक्षमतङ्गजेन्द्रः छायाभरेण जगतां परितापहारी ताटङ्गरत्नमणितल्लजपल्लवश्रीः कारुण्यनाम विकिरन्मकरन्दजालम् कामाक्षि राजति कटाक्षसुरद्रुमस्ते सूर्याश्रयप्रणयिनी मणिकुण्डलांशुलौहित्यकोकनदकाननमाननीया यान्ति तव स्मरहराननकान्तिसिन्धुम् कामाक्षि राजति कटाक्षकलिन्दकन्या प्राप्नोति यं सुकृतिनं तव पक्षपातात् कामाक्षि वीक्षणविलासकलापुरन्ध्री सद्यस्तमेव किल मुक्तिवधूर्वृणीते तस्मान्नितान्तमनयोरिदमैकमत्यम् यान्ति सदैव मरुतामनुकूलभावम् भ्रूवल्लिशक्रधनुरुल्लसितारसार्द्रा कामाक्षि कौतुकतरङ्गितनीलकण्ठा कादम्बिनीव तव भाति कटाक्षमाला गङ्गाम्भसि स्मितमये तपनात्मजेव गङ्गाधरो रसिनवोत्पलमालिकेव वक्त्रप्रभासरसि शैवलमण्डलीव कामाक्षि राजति कटाक्षरुचिच्चटाते
संस्कारतः किमपि कन्दलितान् रसज्ञकेदारसीम्नि सुधियामुपभोगयोग्यान् कल्याणसूक्तिलहरी कलमाङ्कुरान्नः कामाक्षि पक्ष्मलयतु त्वदपाङ्गमेघः चाञ्चल्यमेव नियतं कलयन् प्रकृत्या मालिन्यभूश्रुतिपथाक्रमजागरूकः कैवल्यमेव किमु कल्पयते न तानां कामाक्षि चित्रमपि ते करुणाकटाक्षः सञ्जीवने जननि च्यूतशिलीमुखस्य सम्मोहने शशिकिशोरकशेखरस्य संसम्भने च ममताग्रहचेष्टितस्य कामाक्षि वीक्षणकला परमौषधं ते नीलोऽपिरागमधिकं जनयन् पुरारेः लोलोऽपि भक्तिमधिकां दृढयन् नराणाम् वक्रोऽपि देवि नमतां समतां वितन्वन् कामाक्षि नृत्यतु मयि त्वदपाङ्गपातः कामत्रुहो हृदययन्त्रणजागरूका कामाक्षि चञ्चल त्रिकञ्चलमेखला ते आश्चर्यमम्ब भजतां झटिति स्वकीयसम्पर्क एव विधुनोति समस्तबन्धान् कुण्ठीकरोतु विपदम् मम कुञ्चितभ्रूचापाञ्चितश्रितविदेह भवानुरागः रक्षोपकारमनिशं जनयन् जगत्यां कामाक्षि रामैव ते करुणाकटाक्षः श्रीकामकोटि शिवलोचन शोषितस्य शृङ्गारबीजविभवस्य पुनः प्ररोहे प्रेमाम्बसाद्रमचिरात् प्रचुरेण शृङ्गे केदारमम्ब तव केवलदृष्टिपातम् माहात्म्यशेवधिरसौ तव दुर्विलङ्घ्य संसारविन्ध्यगिरिकुण्ठनकेलिचुञ्चुः धैर्याम्बुधिं पशुपतेश्चुलकीकरोति कामाक्षि वीक्षण विजृम्भण कुम्भजन्मा पीयूषवर्षशिशिरा स्फुटदुत्पलश्रीमैत्री निसर्गमधुरा कृततारकाप्तिः कामाक्षि संश्रितवती वपुरष्टमूर्तेः ज्योत्स्नायते भगवति त्वदपाङ्गमाला अम्बस्मर प्रतिभटस्य वपुर्मनोज्ञम् अम्भोजकाननमिव अञ्चितकण्टकावम् भृङ्गेव चुम्बति सदैव सपक्षपाता कामाक्षि कोमलरुचिस्त्वदपाङ्गमाला केशप्रभापटलनीलवितानजाले कामाक्षि कुण्डलमणि छविदीपशोभे शङ्गे कटाक्षरुचिरङ्गतले कृपाख्या शैलूषिका नटति शङ्करवल्लभे ते अत्यन्तशीतलमतन्द्रयतो क्षणार्धम् मस्तोकविभ्रममनङ्गविलासकन्दम् अल्प
अल्पस्मिताधृतमपार कृपाप्रवाहम् क्षिप्ररोहमचिरान्मयि कामकोटि मन्दाक्षरागतरलीकृति पारतन्त्र्यात् कामाक्षि मन्तरतराम् त्वदपाङ्गडोलाम् आरुह्य मन्दमति कौतुकशालि चक्षुः आनन्दमेति मुहुरर्घशशाकमौलेः त्र्यम्बकम् त्रिपुरसुन्दरि हर्म्यभूमिः अङ्गम् विहार सरसि करुणाप्रवाहः दासाश्च वासवमुखाः परिपालनीयम् कामाक्षि विश्वमपि वीक्षणभूभृतस्ते वागीश्वरी सहचरी नियमेन लक्ष्मीः भ्रूवल्लरी वशकरी भुवनानि गेहम् रूपम् त्रिलोकनयनामृतमम्ब तेषाम् कामाक्षि येषु तव वीक्षणपारतन्त्री माहेश्वरम् झटिति मानसमीनमम्ब कामाक्षि धैर्यजलधौ नितरानिमग्नम् चालेन शृङ्गलयति त्वदपाङ्गनाम्ना विस्तारितेन विषमायुधदाशकोऽसौ उन्मत्य बोधकमलाकरमम्ब जाड्यस्तम्भेरमम् मम मनोविधिने भ्रमन्तम् कुरुष्व तरसा कुटिलाग्रसीम्ना कामाक्षि तावक कटाक्ष महाकुशेन उद्वेलितस्तबकितैः ललितैर्विलासैः उत्थाय देवि तव गाढकटाक्षकुञ्जात् दूरं पलाययतु मोहमृगीकुलं मे कामाक्षि सत्वरमनुग्रह केसरीन्द्रः स्नेहार्द्रताम् विदलितोत्पलकान्तिचोराम् जेतारमेव जगदीश्वरि जेतु कामः मानोधतो मकरकेतुरसौधुनीते कामाक्षि तावक कटाक्ष कृपाणवल्लीम् श्रौतीम्रजन्नपि सदा सरण्यं मुनीनाम् कामाक्षि सन्ततमपि स्मृतिमार्गगामे कौटिल्यमम्ब कथमस्थिरतां च धत्ते चौर्यं च पङ्कजरुचां त्वदपाङ्गपातः नित्यं श्रुतेः परिचितौ यतमानमेव नीलोत्पलं निजसमीप निवासलोलम् प्रीत्यैव पाठयति वीक्षणदेशिकेन्द्रः कामाक्षि किन्तु तव कालिमसम्प्रदायम् भ्रान्त्वा मुहुस्तबकितस्मितफेनराशौ कामाक्षि वक्त्ररुचि सञ्चयकारिराशौ आनन्दति त्रिपुरमर्दन नेत्रलक्ष्मी आलम्ब्य देवि तव मन्दमपाङ्गसेतुम् श्यामा तव त्रिपुरसुन्दरि लोचनश्रीः कामाक्षि कन्दलितमेधुर तारकान्ति ज्योत्स्नावती स्मितरुचापि कथं तनोति स्पर्धामहो कुवलयैश्च तथा च कोरैः कालाञ्जनं च तव देवि निरीक्षणं च
कामाक्षि साम्यसरणिं समुपैति कान्त्या निःशेषनेत्रसुलभं जगदीषु पूर्वम् अन्यत्रिनेत्रसुलभं तुहिनाद्रिकन्ये धूमाङ्कुरो मकरकेतनपावकस्य कामाक्षि नेत्ररुचिनीलिमचातुरीते अत्यन्तमद्भुतमिदं नयनत्रयस्य हर्षोदयं जनयते हरिनाकमौलेः आरम्भलेश समये तव वीक्षणस्य कामाक्षि मूकमपि वीक्षणमात्र नम्रम् सर्वज्ञता सकललोकसमक्षमेव कीर्तिः स्वयं वरणमार्यवती वृणीते कालाम्बुवाहैव ते परितापहारी कामाक्षि पुष्करमदः कुरुते कटाक्षः पूर्वः परं क्षणरुचा समुपैति मैत्रीम् अन्यस्तु सन्ततरुचिं प्रकटीकरोति सूक्ष्मेऽपि दुर्गमतरेऽपि कुरु प्रसादसाहाय्यकेन विचरन् अपवर्गमार्गे संसारपङ्कनिचयेन पतत्यमुक्ते कामाक्षि गाढमवलम्ब्य कटाक्षयष्टिम् कामाक्षि सन्ततमसौ हरिनीलरत्नस्तम्भे कटाक्षरुचिपुञ्जमये भवत्याः बद्धोऽपि भक्तिनिगलैर्मम चित्तहस्ते स्तम्भं च बन्धमपि मुञ्चति हन्तचित्रम् कामाक्षि काश्यमपि सन्ततमञ्जनं च बिभ्रन्निसर्गतरलोऽपि भवत्कटाक्षः वैमल्यमन्वहमनञ्जनता च भूयः स्थैर्यं च भक्तहृदयाय कथं ददाति मन्दस्मितस्तबकितं मणिकुण्डलाशुस्थोमप्रवालरुचिरं शिशिरीकृताशं कामाक्षि राजति कटाक्षरुचे कदम्बम् उद्यानमम्ब करुणाहरिणे क्षणायाः कामाक्षि तावक कटाक्ष महेन्द्र नीलसिंहासनम् श्रुतवतो मकरध्वजस्य साम्राज्यमङ्गलविधौ मणिकुण्डलश्रीः नीराजनोत्सवतरङ्गितदीपमाला मातक्षणं सपयमा तव वीक्षितेन मन्दाक्षितेन सुजनैरपरोक्षितेन कामाक्षि कर्मतिमिरोत्करभास्करेण श्रेयस्करेण मधुपद्युतितस्करेण प्रेमापगापयसि मज्जनमारचय्य युक्तस्मितांशुकृतभस्म विलेपनेन कामाक्षि कुण्डलमणि द्युतिभिर्जटालः श्रीकण्ठमेव भजते तव दृष्टिपातः कैवल्यदाय करुणारसकिङ्कराय कामाक्षि कन्दलित विभ्रमशङ्कराय आलोकनाय तव भक्त शिवङ्कराय मातर्नमोऽस्तु परतन्त्रित शङ्कराय साम्राज्यमङ्गलविधौ मकरध्वजस्य
लोलालकालिकृततोरणमाल्यशोभे कामेश्वरि प्रचलदुत्पलवैजयन्ती चातुर्यमेति तव चञ्चलदृष्टिपातः मार्गेण मञ्जुकचकान्तितमूर्तेन मन्दायमानगमना मदनातुरासौ कामाक्षि दृष्टिरयते तव शङ्कराय सङ्केतभूमिमचिरादभिसारिकेव क्रीडानुवृत्तिरमणीकृतसाहचर्या शैवालितां कलरुचा शशिशेखरस्य कामाक्षि कान्तिसरसीं त्वदपादलक्ष्मीः मन्दं समाश्रयति मज्जनकेलनाय काषायमं शुकमिव प्रकटं दधानो माणिक्यकुण्डलरुचिं ममताविरोधी श्रुत्यन्तसीमनिरतः सुतरां चकास्ति कामाक्षि तावक कटाक्षयतीश्वरोऽसौ पाषाण एव हरिनीलमणिर्दिनेषु प्रम्लानतां कुवलयं प्रकटीकरोति नैमित्तिको जलदमे च किमाप्रतस्ते कामाक्षि शून्यमुपमानम् अपाङ्गलक्ष्म्याः शृङ्गारविभ्रमवती सुतरां सलज्जा नासाग्रमौक्तिकरुचा कृतमन्दहासा श्यामा कटाक्षसुषमा तव युक्तमेतत् कामाक्षि चुम्बति दिगम्बरवक्त्रबिम्बम् नीलोत्पलेन मधुपेन च दृष्टिपातः कामाक्षि तुल्य इति ते कथमामनन्ति शैत्येन निन्दति यदन्वहमिन्दुपादान् पाथोरुहेण यदसौ कलहायते च ओष्ठप्रभापटलविद्रुममुद्रिते ते भ्रूवल्लिवीचि सुभगे मुखकान्तिसिन्धौ कामाक्षि वारिभरपूरणलम्बमान कालाम्बुवाहसरणिं लभते कटाक्षः मन्दस्मितैर्धवलिता मणिकुण्डलांशु सम्पर्कलोहितरुचिः त्वदपाङ्गधारा कामाक्षि मल्लिकुसुमैर्नवपल्लवैश्च नीलोत्पलैश्च रचितेव विभाति माला कामाक्षि शीतलकृपारस निर्झराम्भः सम्पर्कपक्ष्मलरुचिः त्वदपाङ्गमाला गोभिः सदा पुररिपोरभिलक्ष्यमाणा दूर्वा कदम्बकविडम्बनमातनोति हृत्पङ्कजं मम विकासयतु प्रमुष्णन् उल्लासमुत्पलरुचेस्तमसां निरोधा दोषानुषङ्गजडतां जगतां धुनानः कामाक्षि वीक्षणविलासदिनोदयस्ते चक्षुर्विमोहयति चन्द्रविभूषणस्य कामाक्षि तावककटाक्षतमस्वरोहः प्रत्यङ्मुखं तु नयनम्
स्तिमितं मुनीनां प्राकाश्यमेव नयतीति परं विचित्रम् कामाक्षि वीक्षणरुचा युधि निर्जितं ते नीलोत्पलं निरवशेषगताभिमानम् आगत्य तत्परिसरं श्रवणावतं स व्याजेन नूनमभयार्तनं मातनोति आश्चर्यमम्बमदनाभ्युदयावलम्बः कामाक्षि चञ्चलनिरीक्षण विभ्रमस्ते धैर्यं विधूय तनुते हृदि रागबन्धम् शम्भो सदेव विपरीततया मुनीनां जन्तो सकृत् प्रणमतो जगदीड्यतां च तेजस्वितां च निशितां च मतिं सभायां कामाक्षिमाक्षिकज्जरीमिव वैखरीं च लक्ष्मीं च पक्ष्मलयति क्षणवीक्षणं ते कादम्बिनी किमयतेन जलानुषङ्गम् भृङ्गावली किमुररीकुरुते न पद्मम् किं वा कलिन्दतनया सहतेन भङ्गम् कामाक्षि निश्चयपदं न तवाक्षि लक्ष्मीः काकोलपावकतृणी अरणेऽपि दक्षः कामाक्षि बालकसुधाकरशेखरस्य अत्यन्तशीतलतमोऽप्यनुपारतं ते चित्तं विमोहयति चित्रमयं कटाक्षः कार्पण्यपूरपरिवर्धितमम्ब मोहकन्दोत्कृतं भवमयं विषपादपं मे तुङ्गं चिनत्तु तुहिनाद्रिसुते भवत्याः काञ्चीपुरेश्वरि कटाक्षकुठारधारा कामाक्षि घोरभवरोगचिकित्सनार्थम् अभ्यर्थदेशिक कटाक्षभिषक् प्रसादात् तत्रापि देवि लभते सुकृते कदाचित् अन्यस्य दुर्लभमपाङ्गमहौषधं ते कामाक्षि देशिककृपाङ्कुरमाश्रयन्तो नानातपोनियमनाशितपाशबन्धाः वासालयं तव कटाक्षममुं महान्तो लब्ध्वा सुखं समधियो विचरन्ति लोके साकूतसंलपितसंभृतमुग्धहासं व्रीडानुरागसहचारि विलोकनं ते कामाक्षि कामपरिपन्थिनि मारवीरसाम्राज्य विभ्रमदशां सफलीकरोति कामाक्षि विभ्रमबलैकनिधिर्विधाय भ्रूवल्लि चापकुटिली कृतिमेव चित्रं स्वाधीनतां तव निनाय शशाङ्कमौलेः अङ्गार्धराज्यसुखलाभमपाङ्गवीरः कामाकुरैकनिलयस्तव दृष्टिपातः कामाक्षि भक्तमनसां प्रददातु कामान् रागान्वितः स्वयमपि प्रकटीकरोति वैराग्यमेव कथमेष महामुनीनाम्
कलहायते ते कामाक्षि कालि मम देन सदा कटाक्षः चित्रं तथापि नितराममुमेव दृष्ट्वा सोत्कण्ठयेव रमते किल नीलकण्ठः कामाक्षि मन्मथरिपुं प्रतिमारतापमोहान्धकार जलदागमनेन नृत्यन् दुष्कर्म कञ्जुकिकुलं कबलीकरोतु व्यामिश्रमे चकरुचिस्त्वदपाङ्गकेके कामाक्षि मन्मथरिपोरवलोकनेषु कान्तं पयोजमिव तावकमक्षिपादम् प्रेमागमो दिवसवत्विकजीकरोति लज्जाभरो रजनिवन्मुकुलीकरोति मूको विरिञ्चति परं पुरुषः कुरूपः कन्दर्पति त्रिदश राजति किं पचानः कामाक्षि केवलमुपक्रमकाल एव लीलातरङ्गितकटाक्षरुचक्षणं ते नीलालकामधुकरन्ति मनोज्ञनासा मुक्तारुचः प्रकटकन्दभिसाङ्कुरन्ति कारुण्यमम्बमकरन्दति कामकोटि मन्ये ततः कमलमेव विलोचनं ते आकाङ्क्ष्यमाणफलदानविचक्षणायाः कामाक्षि तावक कटाक्षक कामधेनोः सम्पर्क एव कथमम्ब विमुक्तपाशबन्धाः स्फुटं तनुभृतः पशुतां त्यजन्ति संसारधर्म परितापजुषां नराणां कामाक्षि शीतलतराणि तवेक्षितानि चन्द्रातपन्ति घनचन्दनकर्दमन्ति मुक्ता गुणन्ति हिमवारि निषेचनन्ति प्रेमाम्बुराशि सततस्नपितानि चित्रं कामाक्षि तावक कटाक्ष निरीक्षणानि सन्धुक्षयन्ति मुहुरिन्धनराशिरीत्या मारद्रुहो मनसि मन्मथ चित्रभानुम् कालाञ्जनप्रतिभटं कमनीयकान्त्या कन्दर्पतन्त्रकलया कलितानुभावम् काञ्चीविहाररसिके कलुषार्तिचोरम् कल्लोलयस्वमयिते करुणाकटाक्षम् क्रान्तेन मन्मथमदेन विमोह्यमान स्वान्तेन चूततरुमूलगतस्य पुंसः कान्तेन किञ्चिदवलोकय लोचनस्य प्रातेन मां जननि काञ्चीपुरी विभूषे कामाक्षि केऽपि सुजनास्त्वदपाङ्गसङ्गे कण्ठेन कन्दलितकालिमसम्प्रदायाः उत्तंसकल्पितचकोरकुटुम्बपोषाः नक्तं दिवप्रसवभूनयना भवन्ति नीलोत्पलप्रसवकान्तिनिदर्शनेन कारुण्यविभ्रमजुषा तव वीक्षणेन कामाक्षि कर्मजलदेः कलशीसुतेन पाशत्रया त्वयममी परिमोचनीया अत्यन्तचञ्चलमकृत्र
परिममञ्जनं किं झङ्कारभङ्गिरहिता किमु भृङ्गमाला धूमाङ्कुर किमु हुताशन सङ्गहीनः कामाक्षि नेत्ररुचि नीलिमकन्दलीते कामाक्षि नित्यमयमञ्जलिरस्तु मुक्तिबीजाय विभ्रममदोदय घूर्णिताय कन्दर्पदर्प पुनरुद्भव सिद्धिदाय कल्याणदाय तव देवी त्रिगञ्जलाय दर्पाङ्कुरो मकरकेतन विभ्रमाणां निन्दाङ्कुरो विदलितोत्पलचातुरीणां दीपाङ्कुरो भवतमिश्रकदम्बकानां कामाक्षि पालयतु मां त्वदपाङ्गपातः कैवल्य दिव्यमणिरोहण पर्वतेभ्यः कारुण्य निर्झय पयः कृतमज्जनेभ्यः कामाक्षि किङ्करित शङ्कर मानसेभ्यः तेभ्यो नमोऽस्तु तव वीक्षण विभ्रमेभ्यः अल्पीय एव नवमुत्पलमम्बहीना मीनस्य वासरणिरम्बुरुहां च किं वा दूरे मृगीदृगसमञ्जसमञ्जनं च कामाक्षि वीक्षणरुचौ तव तर्कयामः मिश्रे भवद्भसित पङ्किल शङ्करोरसीमाङ्गणे किमपि रिङ्खणमादधानः हेलावधूतललितश्रवणोत्पलोऽसौ कामाक्षि बालैव राजति ते कटाक्षः प्रौढीकरोति विदुषां नवसूक्तिघाटीचूताटवीषु बुधकोकिललाल्यमालम् माध्वीरसं परिमलं च निरर्गलं ते कामाक्षि वीक्षण विलास वसन्तलक्ष्मीः कूलं कषं वितनुते करुणाम्बुवर्षी सारस्वतं सुकृतिनः सुलभं प्रवाहम् तुच्छीकरोति यमुनाम्बुतरङ्गभङ्गीम् कामाक्षि किं तव कटाक्ष महाम्बुवाहः जागर्ति देवि करुणाशुकसुन्दरी ते काडङ्गरत्नरुचिताडिमखण्डशोणे कामाक्षि निर्भर कटाक्ष मरीचि पुञ्ज माहेन्द्र नीलमणिपञ्जर मध्यभागे कामाक्षि सत्कुवलयस्य सगोत्रभावात् आक्रामति श्रुतिमसौ तव दृष्टिपातः किं च स्फुटं कुटिलतां प्रकटीकरोति भ्रूवल्लरी परिचितस्य फलं किमेतत् एषा तवाक्षि सुषमा विषमायुधस्य नाराजवर्षलहरी नगराजकन्ये शङ्के करोति शतधा हृदि धैर्यमुद्रां श्रीकामकोटियदसौ शिशिरांशुमौलेः बाणेन पुष्पधनुषः परिकल्प्यमाणत्राणेन भक्तमनसां करुणाकरेण कोणेन कोमलदृशस्तव कामकोटि शोणेन शोषय शिवे मम शोकसिन्धुम् मारद्रुहा मुकुटसीमनिलाल्यमाले
मन्दाकिनी पयसिते कुटिलं चरिष्णुः कामाक्षि कोपरभसाद वलमानमेन सन्देहमङ्कुरयति क्षणमक्षिपातः कामाक्षि संवलितमौक्तिककुण्डलांशु चञ्चत्सितः श्रवणचामर चातुरीकः स्तम्भे निरन्तरम् अपाङ्गमये भवत्या बद्धश्चकास्ति मकरध्वज मत्तहस्ते यावत् कटाक्षरजनी समयागमस्ते कामाक्षि तावत् चिरान्नमता नराणाम् आविर्भवत्यमृतदीदिति बिम्बमम्ब संविन्मयम् हृदयपूर्वगिरीन्द्रशृङ्गे कामाक्षि कल्पविटपीव भवत्कटाक्षो दित्सु समस्तविभवम् नमताम् नराणाम् भृङ्गस्य नीलनलिनस्य च कान्ति सम्पत् सर्वस्वमेव हरतीति परम् विचित्रम् अत्यन्तशीतलम् अनर्कलकर्मपाककाकोलहारिसुलभम् सुमनोभिरेतत् पीयूषमेव तव वीक्षणमम्ब किन्तु कामाक्षि नीलमिदमित्ययमेव भेदः अज्ञातभक्तिरसमप्रसरद्विवेकम् अत्यन्तगर्वमनधीतसमस्तशास्त्रम् अप्राप्तसत्यमसमीपगतम् च मुक्तेः कामाक्षि नैव तव काङ्क्षति दृष्टिपातः पातेन लोचनरुचेस्तव कामकोटि पूतेन पातकपयोधिभयातुराणाम् पूतेन तेन नवकाञ्चन कुण्डलांशु वीतेन शीतलय भूध